श्रीमान् वेङ्कटनाथ कवितार्किक श्रीवेदान्ताचार्यवर्यो मे सन्निधत्तां सदाकृति ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवोपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवोपास्महे विशुद्धविज्ञानगणस्वरूपं विज्ञानशामतदेक्षं दयानिधिं देवदां शरण्यं देवं हयग्रीवं प्रपद्ये दिशन्तु मे देव सदा त्वदीया दयातरङ्गान् सदा कटाक्षाः श्रोत्रेषु अमृतं क्षणन्तीं सरस्वतीं संसदकामधेनुं शेषत्पादेशनाथः विदग्धगोष्ठीसमराङ्गणेश्वरचिकीर्षमेकदार्खेन्द्र वाग्रसिंहानमभ्युपेयाः व्याख्यामुद्रां करसरसजे पुस्तकं श्मेतक्रे बिभ्रद्भिन्नस्फटिकरुचिरे उन्दरेकेन सम्लानश्रेरमधुहृदयं श्वेप्लावयन् मामाविर्भूयादनगमयिमा मानसे भागदीशः व्याख्यामुद्रां करसरसजय पुस्तकं संगतक्रे बिभ्रद्भिन्नस्फटिकरुचिरे उन्दरेकेन श्वेप्लावयन् आविर्भूयादनगमयिमा मानसे भागदीशः Okay. So conversation, no, we are doing conversation actually. Through conversation we revised everything. Here ekaha putraha. Here we can say one thing. Numbers to be replaced by kati. Kati means how many. Kati putraha, kati mrigaha. Kati mrigaha also. See, we can start from kati mrigaha, kati putraha, kati gajaha. Like this we can ask. Okay, kati is common for male and female. Okay, so ekaha putraha, kati putraha nu keta kuda ekaha putraha nu solla, dvau putrau nu solla, trayaha putraha nu solla, chatvaraha putraha nu solla. Okay ba? என்ன கொஸ்டினிங்க? கதி புத்ராஹ அப்படின்னா இது எல்லாத்துக்குமே சொல்ல. அதே மாதிரி கதி மிருகாஹ கதி மிருகாஹன்னு எவ்வளவு மிருகங்கள் உள்ளன அப்படின்னு அர்த்தம். சரியா? இங்க கஜாஹ கதி கஜாஹ. சரியா? இப்ப பதில் என்ன? கதி புத்ராஹன ஏகஹா புத்ரஹா சொல்லலாம், த்வௌ புத்ரவும் சொல்லலாம், த்ரயஹா புத்ராவும் சொல்லலாம், சத்வாரஹா புத்ராவும் சொல்லலாம். சரியா? அதே மாதிரி கதி கஜாஹ, ஏகஹா கஜஹ, த்வௌ கஜௌ, த்ரயஹா கஜாஹ, சத்வாரஹா கஜா, எல்லாமே ஆன்சர் தான். சரியா? படிங்க பாப்போம் இத. கதி புத்ராஹ ஏகஹ புத்ரஹ, கதி புத்ராஹ த்வௌ புத்ரௌ, கதி புத்ராஹ த்ரயஹ புத்ராஹ, கதி புத்ராஹ சத்வாரஹ புத்ராஹ, கதி மிருகாஹ ஏகஹ மிருகः, கதி மிருகாஹ த்வௌ மிருகௌ, கதி மிருகாஹ த்ரயஹ மிருகாः, கதி மிருகாः चत्वारः मृगाः, कति गजाः एकः गजः, कति गजाः द्वौ गजौ, कति गजाः त्रयः गजाः, कति गजाः चत्वारः गजाः. कति पुत्राः एकः पुत्रः, कति पुत्राः द्वौ पुत्रौ, कति पुत्राः त्रयः पुत्राः, कति पुत्राः चत्वारः पुत्राः, कति मृगाः एकः मृगः, कति मृगाः द्वौ मृगौ, कति मृगाः त्रयः मृगाः, कति मृगाः चत्वारः मृगाः, कति गजाः एकः गजः, कति गजाः द्वौ गजौ, कति गजाः त्रयः गजाः, कति गजाः चत्वारः गजाः. अडियन् धन्यस्मि. अडियन् धन्योस्मि. कति पुत्राः एकः पुत्रः,
कति पुत्राः द्वौ पुत्रौ कति पुत्राः त्रयः पुत्रः कति पुत्रः चत्वारः पुत्रः कति मृगाः एकः मृगः कति मृगः द्वौ मृगौ कति मृगः त्रयः मृगः कति मृगाः कति मृगाः चत्वारः मृगः कति गजः एकः गजः कति गजः द्वौ गजौ कति गजः त्रयः गजः कति गजः चत्वारः गजाः हरियाणा अनन्तरं शेषश्री वासिकलामा कति पुत्राः एकः पुत्रः कति पुत्राः द्वौ पुत्रौ कति पुत्राः त्रयः पुत्राः कति पुत्राः चत्वारः पुत्राः कति मृगाः एकः मृगः कति मृगाः द्वौ मृगौ कति मृगाः त्रयः मृगाः कति मृगाः चत्वारः मृगाः कति गजाः एकः गजः कति गजाः द्वौ गजौ कति गजाः त्रयः गजाः कति गजाः चत्वारः गजाः कति पुत्राः एकः पुत्रः कति पुत्राः द्वौ पुत्रौ कति पुत्राः त्रयः पुत्राः कति पुत्राः चत्वारः पुत्राः कति मृगाः एकः मृगाः कति मृगाः द्वौ मृगौ कति मृगाः त्रयः मृगः कति मृगाः चत्वारः मृगाः कति गजाः एकः गजः कति गजाः द्वौ गजौ कति गजाः त्रयः गजाः कति गजाः चत्वारः गजाः धन्यवाद இப்போ இதேதான் இங்கேயும் கத்தி பாலாக ஓகேவா அதே மாதிரி கத்தி லதாக அதே மாதிரி இங்க கத்தி மாலாக ஓகேவா இதையும் படிக்கட்டும் இதே மாதிரிதான் இங்க கீழியும் கதி பலானி கதி மித்ராணி கதி பாத்ராணி படிக்கட்டும் மொத்தமா படிக்கிறத விட படிக்கட்டும் कति बलाः एका बाला कति बालाः कति बालाः एका बाला कति बालाः द्वे बाले कति बालाः तिस्रः बालाः कति बालाः चतुस्रः बालाः कति लताः एका लता कति लताः द्वे लते कति लताः
तिस्रः लताः कति लताः चतुस्रः लताः कति मालाः एका माला कति मालाः द्वे माले कति मालाः तिस्रः मालाः कति मालाः चतुस्रः मालाः कति फलानि एकं फलं कति फलानि द्वे फले कति फलानि त्रीणि फलानि कति फलानि चत्वारि फलानि कति मित्राणि एकं मित्राणि कति एकं मित्रं कति मित्राणि द्वे मित्रे कति मित्राणि त्रीणि मित्राणि कति मित्राणि चत्वारि मित्राणि कति पात्राणि एकं पात्रं कति पात्राणि द्वे पात्रे कति पात्राणि त्रीणि पात्राणि कति पात्राणि चत्वारि पात्राणि कति बालाः एका बाला कति बालाः द्वे बाले कति बालाः तिस्रः बालाः कति बालाः चतस्रः बालाः कति लताः एका लता कति लताः द्वे लते कति लताः तिस्रः लताः कति लताः चतस्रः लताः कति मालाः एका माला कति मालाः द्वे माले कति मालाः तिस्रः मालाः कति मालाः चतस्रः मालाः कति फलानि एकं फलं कति फलानि द्वे फले कति फलानि त्रीणि फलानि कति फलानि चत्वारि फलानि कति मित्राणि एकं मित्रं कति मित्राणि द्वे मित्रे कति मित्राणि त्रीणि मित्राणि कति मित्राणि चत्वारि मित्राणि कति पात्राणि एकं पात्रं कति पात्राणि द्वे पात्रे कति पात्राणि त्रीणि पात्राणि कति पात्राणि चत्वारि पात्राणि अडियन् धन्यस्मि अडियन् कति बालाः एका बाला कति बालाः द्वे बालो कति बालाः द्वे बाले कति I didn't book which reading. I didn't straight. Chena unadiya? I didn't mistake. Kati balah tisrah balah kati balah चतुस्रः बालाः कति लताः एका लता कति लताः द्वे लते कति लताः तिस्रः लताः कति लताः चतुस्रः लताः कति मालाः एका माला कति मालाः द्वौ मालो कति मालाः तिस्रः मालाः कति मालाः चतुस्रः मालाः कति फलानि एकं फलानि कति फलानि एकं फलानि कति फलानि द्वौ फलो
कति फलौ द्वे फले मा द्वौ फलौ इल्ल द्वे फले द्वे फले कति फलानि त्रीणि फलानि कति फलानि चत्वारि फलानि कति मित्राणि एकं मित्रं कति मित्राणि द्वे मित्रे कति मित्राणि त्रीणि मित्राणि कति मित्राणि चत्वारि मित्राणि कति पात्राणि एकं पात्रमस्ति कति पात्राणि द्वे पात्रे कति पात्राणि त्रीणि पात्राणि कति पात्राणि चत्वारि पात्राणि धन्यवादः कति बालाः एका बाला कति बालाः द्वे बाले कति बालाः तिस्रः बालाः कति बालाः चतस्रः बालाः कति लताः एका लता कति लताः द्वे लते कति लताः तिस्रः लताः कति लताः चतस्रः लताः कति बालाः एका बाला कति हलो वाला बाला what माला वाला वा बाला वा माला वा स्वामी पढ़िया कति बालाः एका बाला वा माला वा मालाः एका माला कति मालाः द्वे माले कति मालाः तिस्रः मालाः कति मालाः चतस्रः मालाः कति फलानि एकं फलं कति फलानि द्वे फले कति फलानि त्रीणि फलानि कति फलानि चत्वारि फलानि कति मित्राणि एकं मित्रं कति मित्राणि द्वे मित्रे कति मित्राणि त्रीणि मित्राणि कति मित्राणि चत्वारि मित्राणि कति पात्राणि एकं पात्रं कति पात्राणि द्वे पात्रे कति पात्राणि त्रीणि पात्राणि कति पात्राणि चत्वारि पात्राणि धन्यवादः कति बालाः एका बाला कति बालाः द्वे बाले कति बालाः तिस्रः बालाः कति बालाः चतस्रः बालाः कति लताः एका लता कति लताः द्वे लते कति लताः तिस्रलताः कति लताः चतस्रः लताः कति मालाः एका माला कति मालाः द्वे माले कति मालाः तिस्रः मालाः कति मालाः
चतस्रः बालाः कति फलानि एकं फलं कति फलानि द्वे फले कति फलानि त्रीणि फलानि कति फलानि चत्वारि फलानि कति मित्राणि एकं मित्रं कति मित्राणि द्वे मित्रे कति मित्राणि त्रीणि मित्राणि कति मित्राणि चत्वारि मित्राणि कति पात्राणि एकं पात्रं कति पात्राणि द्वे पात्रे कति पात्राणि त्रीणि पात्राणि कति पात्राणि चत्वारि पात्राणि धन्यवादः कति बालाः एका बाला कति बालाः द्वे बाले कति बालाः तिस्रः बालाः कति बालाः चतस्रः बालाः कति लताः एका लता कति लताः द्वे लते कति लताः तिस्रः लताः कति लताः चतस्रः लताः कति मालाः एका माला कति मालाः द्वे माले कति मालाः तिस्रः मालाः कति मालाः चतस्रः मालाः कति फलानि एकं फलं कति फलानि द्वे फले कति फलानि त्रीणि फलानि कति फलानि चत्वारि फलानि कति मित्राणि एकं मित्रं कति मित्राणि द्वे मित्रे कति मित्राणि त्रीणि मित्राणि कति मित्राणि चत्वारि मित्राणि कति पात्राणि एकं पात्रं कति पात्राणि द्वे पात्रे कति पात्राणि त्रीणि पात्राणि कति पात्राणि चत्वारि पात्राणि धन्यवादः कति बालाः एका बाला कति बालाः द्वे बाले कति बालाः तिस्रः बालाः कति बालाः चतस्रः बालाः कति लताः एका लता कति लताः द्वे लते कति लताः तिस्रः लताः कति लताः चतस्रः लताः कति मालाः एका माला कति मालाः द्वे माले कति मालाः तिस्रः मालाः कति मालाः चतस्रः मालाः एकं कति फलानि एकं फलं कति फलानि द्वे फले कति फलानि त्रीणि फलानि कति फलानि चत्वारि फलानि कति मित्राणि कति मित्रम् एकं मित्रं कति मित्राणि द्वे मित्रे कति मित्राणि त्रीणि मित्राणि कति मित्राणि चत्वारि मित्राणि कति पात्राणि एकं पात्रं कति पात्राणि द्वे पात्रे कति पात्राणि त्रीणि पात्राणि कति पात्राणि चत्वारि पात्राणि धन्योऽस्मि அடியன் சுவாமி எல்லா குழந்தைகளுமே வாசிச்சாடியா வாசிச்சாலா சரி ஓகே இப்போ இதுலயே verb ஆட் பண்ணலாம் அடுத்தது போனோம்னா என்ன இருக்குது இந்த லாஸ்ட் பிரச்சனாக அப்புறம் படிப்போம் அடுத்த வாரம் படிப்போம் இதுலயே என்ன பண்ணலாம் இதுலயே என்ன பண்ணலாங்க पुत्रः இருக்கா कति पुत्राः
एकः पुत्रः द्वौ पुत्रौ त्रयः पुत्राः चत्वारः पुत्राः சுதா என்ன பண்றோம் நம்ம பண்ணவே படிக்கவே இல்லை நம்ம எத்தனை பிள்ளைகள் எத்தனை மிருகங்கள் எத்தனை யானைகள் இவ்வளவுதான் கேட்டோம் இப்போ இவ என்ன பண்றான்னு கேட்கலாமா இப்போ கதி புத்திராக ஃபார் எக்ஸாம்பிள் கச்சந்தி கச்சந்தி கச்சந்தின்னா என்ன கோன்னு அர்த்தம் ஓகே கதி மிருகா நான் இங்கே கரெக்ட் பண்றேன் கதி மிருகாः சரந்தி சரந்தி சரந்தினா என்ன கிரேசிங் அர்த்தம் சரந்தினா என்ன அர்த்தம் கிரேசிங் கிரேசிங்னா என்ன மேயறது புல்லு மேயறது இருக்கு இல்லையா கிரேசிங் அடுத்தது கதி கஜாः சலந்தி பிபந்தி எது வேணாலும் எடுத்துக்கலாம் கதி கஜாः சலந்தி சலந்தி பிபந்தி எது வேணாலும் பண்ணலாம் கதி புத்திராः வதந்தி ஓகேவா கச்சந்தி சொன்னோம் இல்லையா அதை எடுத்துடலாம் ஆமா அதை எடுத்தாச்சு இப்போ வதந்தி கேள்வி கதி புத்திராः வதந்தி கேள்வி ஆனா ஏகः புத்திரः வததி அந்த இடத்துல வதந்தி வரக்கூடாது ஏன்னா ராமஹா சலதி தான் படிச்சிருக்கோம் தீல தான் படிச்சிருக்கோம் ஏகவச்சனத்துக்கு தீ द्विवचनத்துக்கு द्वौ पुत्रौ वदतः தீதஹ அந்தி படிச்சோம்ல முன்னாடி தீ தஹ அந்தி இத வந்து பயன்படுத்தணும் ஏகஹ புத்திரஹ வததி द्वौ पुत्रौ वदतः त्रयः पुत्राः वदन्ति அதே மாதிரி चत्वारः இந்த வந்து காமன் ஃபார் போத் त्रयः पुत्राः वदन्ति चत्वारः पुत्राः वदन्ति ओके அடுத்தது ஏகஹ மிருகஹ சரந்தி கேட்டோம் இல்லையா क्वेश्चन ஏகஹ மிருகஹ சரதி சரதி ஓகேவா இங்க சரதஹ சரதஹ வரணும் தீதஹ ஏகவச்சனத்துக்கு தீ द्विवचनத்துக்கு தஹ பகுவச்சனத்துக்கு அந்தி ஓகேவா இங்க வந்து சரந்தி சரந்தி ஓகேவா அடுத்து ஏகஹ கஜஹ சலதி சொன்னோம் சலதி ஏகஹ கஜஹ சலதி द्वौ गजौ சலதஹ நீங்க இல்லனா என்ன கூட சொல்லலாம் நீங்க காததஹ காததி காததஹ காதந்தி இருக்கு இல்லையா காததி அதையும் பயன்படுத்திக்கலாம் ஒன்றும் பிரச்சனை கிடையாது நம்ம இஷ்டம் தான் எந்த வேர்ப் வேணாலும் சலதஹ காததஹ இங்க வரும்போது பகுவச்சனத்துக்கு வரும்போது என்ன சொல்லணும் காதந்தி ஓகேவா படிங்க பாப்போம் இப்ப படிங்க பாப்போம் இந்த சலத்தியை கூட நீங்க வேணும்னா மாத்திக்கலாம் சரியா சலந்தி பட் கேள்வி கேட்கும் பொழுது ப்ளூரல்ல கேள்வி கேட்கணும் சரியா ப்ளூரல்ல கேள்வி கேட்கும்போது ப்ளூரல்ல எத்தனை பேர் அங்க சாப்பிட்றா அப்படின்னா இல்ல ஒருத்தர் தான் சாப்பிட்றாரு தமிழ் கூட அப்படிதானே கேட்போம் எத்தனை பேர் அங்க சாப்பிட்றா அப்படின்னும் இல்ல ஒருத்தர் தான் சாப்பிட்றாரு இல்ல 2 பேர் தான் சாப்பிட்றாரு நிறைய பேர் சாப்பிட்றாங்க அதே மாதிரிதான் சரியா ஏன்னா சம்ஸ்கிருதத்துல தமிழ் மூலமா கத்துக்கிறது ரொம்ப ரொம்ப சுலபம் இந்தியன் ஏதாவது எனி இந்தியன் லாங்குவேஜ் அது மூலம் கத்துக்கிறது ரொம்ப ரொம்ப சுலபம் அதுவும் தமிழ் மூலமா கத்துக்கிறது ரொம்ப ரொம்ப சுலபம் இங்கிலீஷ் மூலமா கத்துக்கிறது ரொம்ப கொஞ்சம் கஷ்டம்தான் ஓகே சரி இப்ப படிங்க பார்ப்போம் இது வந்து கேள்வி நான் வந்து இதோட கலரை மாத்திடுறேன் இதோட கலரை கேள்வியோட கலரை மட்டும் நான் மாத்திடுறேன் நான் ஆன்சர்ஸ் எல்லாம் ப்ளூல இருக்கு சரியா படிங்க பாப்போம் யார் ஸ்டார்ட் பண்றீங்க कति पुत्राः वदन्ति कति पुत्राः वदन्ति एकः पुत्रः वदति कति पुत्राः वदन्ति द्वौ पुत्रौ वदतः कति पुत्राः वदन्ति त्रयः पुत्राः वदन्ति कति पुत्राः वदन्ति
चत्वारि पुत्राः वदन्ति कति मृगाः चरन्ति एकः मृगः चरति कति मृगाः चरन्ति द्वौ मृगौ चरतः कति मृगाः चरन्ति त्रयः मृगाः चरन्ति कति मृगाः चरन्ति चत्वारः मृगाः चरन्ति कति गजाः चलन्ति एकः गजः चलति कति गजाः चलन्ति द्वे गजौ चलतः कति गजाः चलन्ति त्रयः गजाः चलन्ति कति गजाः चलन्ति चत्वारः गजाः चलन्ति कति पुत्राः वदन्ति एकः पुत्रः वदति कति पुत्राः वदन्ति द्वौ पुत्रौ वदतः कति पुत्राः वदन्ति त्रयः पुत्राः वदन्ति कति पुत्राः वदन्ति चत्वारः पुत्राः वदन्ति कति मृगाः चरन्ति एकः मृगः चरति कति मृगाः चरन्ति द्वौ मृगौ चरतः कति मृगाः चरन्ति त्रयः मृगाः चरन्ति कति मृगाः चरन्ति चत्वारः मृगाः चरन्ति कति गजाः चलन्ति एकः गजः चलति कति गजाः खादन्ति एकः गजः खादति कति गजाः चलन्ति द्वौ गजौ चलतः कति गजाः खादन्ति द्वौ गजौ खादतः कति गजाः चलन्ति त्रयः गजाः चलन्ति कति गजाः खादन्ति त्रयः गजाः खादन्ति कति गजाः चलन्ति चत्वारः गजाः चलन्ति कति गजाः खादन्ति चत्वारः गजाः खादन्ति अडियन् धन्यस्मि अडियन् कति पुत्राः वदन्ति एकः पुत्रः वदति कति पुत्राः वदन्ति द्वौ पुत्रौ वदतः कति पुत्राः वदन्ति त्रयः पुत्राः वदन्ति कति पुत्राः वदन्ति चत्वारः पुत्राः वदन्ति कति मृगाः चरति एकः मृगः चरन्ति कति मृगाः चरन्ति द्वौ मृगौ चरतः कति मृगाः चरन्ति त्रयः मृगाः चरन्ति कति मृगाः चरन्ति चत्वारः मृगाः चरन्ति कति गजाः चलन्ति कति गजाः खादन्ति एकः गजः खादति कति गजाः खादन्ति कति गजाः खादति द्वौ गजौ खादतः कति गजाः खादति त्रयः गजाः खादति कति गजाः खादति चत्वारः कति गजाः खादन्ति स्वामी कति गजाः खादन्ति सरिया अडियन् कति पुत्राः वदन्ति एकः पुत्रः वदति
एकः पुत्रः वदति कति पुत्राः वदन्ति द्वौ पुत्रौ वदतः कति पुत्राः वदन्ति कति पुत्राः वदन्ति त्रयः पुत्राः वदन्ति कति मृगाः चरन्ति एकः मृगः चरति कति मृगाः चरन्ति द्वौ मृगौ चरतः कति मृगाः चरन्ति त्रयः मृगाः चरन्ति कति गजाः चलन्ति और खादन्ति एकः गजः चलति खादति take anyone hello swami take anyone chalati or khadati chalanti or khadanti you take anyone chalanti na walking nartham okay va khadanti na eating nartham which one you want to question kati gajaha chalantiya illa kati gajaha khadantiya कति गजाः चलन्ति एकः गजः चलति कति गजाः चलन्ति द्वौ गजौ चलतः कति गजाः चलन्ति त्रयः गजाः चलन्ति இன்னும் சொல்லடியே சொல்லுங்க அடியே कति पुत्राः वदन्ति एकः पुत्रः वदति कति पुत्राः वदन्ति द्वौ पुत्रौ वदतः कति पुत्राः वदन्ति त्रयः पुत्राः वदन्ति कति पुत्राः वदन्ति चत्वारः पुत्राः वदन्ति एकः कति मृगाः चरन्ति एकः मृगः चरन्ति कति मृगाः चरन्ति द्वौ मृगौ चरतः कति मृगाः चरन्ति त्रयः मृगाः चरन्ति कति मृगाः चरन्ति चत्वारः मृगाः चरन्ति कति गजाः चलन्ति चलन्ति ओके एकः गजः चलति कति गजाः चलन्ति द्वौ गजौ चलतः कति गजाः चलन्ति त्रयः गजः चलन्ति कति गजाः चलन्ति चत्वारः गजाः चलन्ति धन्यवादः कति पुत्राः वदन्ति एकः पुत्रः वदति कति पुत्राः वदतः द्वौ पुत्रौ वदतः कति पुत्राः वदन्ति त्रयः पुत्राः वदन्ति कति पुत्राः वदन्ति चत्वारः पुत्राः वदन्ति कति मृगाः चरति एकः मृगः चरति कति मृगाः चरतः द्वौ मृगौ चरतः कति मृगाः चरन्ति त्रयः मृगाः चरन्ति कति मृगाः चरन्ति
चत्वारः मृगाः चरन्ति कति गजाः खादति एकः गजः खादति कति गजाः खादतः द्वौ गजौ खादतः कति गजाः खादन्ति त्रयः गजाः खादन्ति कति गजाः खादन्ति चत्वारः गजाः खादन्ति धन्यवादः कति पुत्राः वदन्ति एकः पुत्रः वदति कति पुत्राः वदन्ति द्वौ पुत्रौ वदतः कति पुत्राः वदन्ति त्रयः पुत्राः वदन्ति कति पुत्राः वदन्ति चत्वारः पुत्राः वदन्ति कति मृगाः चरन्ति कति एकः मृगः चरति कति मृगाः चरन्ति द्वौ मृगौ चरतः कति मृगाः चरन्ति त्रयः मृगाः चरन्ति कति मृगाः चरन्ति चत्वारः मृगाः चरन्ति कति गजाः चलन्ति एकः गजः चलन्ति कति गजाः चलन्ति कति द्वौ गजौ चलतः कति गजाः चलन्ति त्रयः गजाः खादन्ति चलन्ति कति गजाः चलन्ति चत्वारः गजाः चलन्ति ऑडियन्स धन्यवादः அடியன் சுவாமி குழந்தைகள் எல்லாருமே வாசிச்சாடி இப்போ கதி பாலாக என்ன சொல்லலாம் வதந்தி அங்க சொல்லியாச்சு அதனால இங்க கேலந்தினா விளையாடுறது ஓகேவா இங்க வந்து கேலத்தி மாத்தி வருதோ ஓகே खेलतः खेलन्ति ओकेवा खेलन्ति कति बालाः खेलन्ति அடுத்தது एका लता द्वे लते இல்ல என்ன சொல்லலாம் ஏகா லதா லதானா என்ன எடுத்துக்கலாம் கிரீப்பர் எடுத்துக்கிறதா இல்ல ஒரு பர்சன் எடுத்துக்கலாமா पश्यति पर्सन எடுத்துடலாம் पश्यन्ति कति लताः पश्यन्ति पश्यति पश्यतिना பார்க்கிறதுன்னு அர்த்தம் ஓகே पश्यतः पश्यन्ति ओकेवा पश्यति पश्यतः पश्यन्ति ஓகேவா அடுத்தது ஏகா மாலா என்ன பண்றா தாவத்தின்னு என்ன ஓடுறது மாலான்னு ஒரு பொண்ணோட பேரு வச்சுக்கலாமா அப்படி வச்சுக்கலாம் மாலா ஏகா மாலா தாவதி இங்க தாவந்தி சரியா இங்க வந்து சொல்லுங்க அடியே कति बालाः खेलन्ति इருக்கு कति लताः पश्यन्ति इருக்கு कति बालाः धावति पश्यन्ति को धावति को என்ன டிஃபரன்ஸ் धावति सिंगुलर धावन्ति प्लूरल ஒரு பெண் ஓடுகிறாள் இரண்டு பெண்கள் ஓடுகிறார்கள் பல பெண்கள் ஓடுகிறார்கள் ஓடுகிறார்கள் வித்தியாசம் இருக்குல்ல அதுதான்
धावतः ओके धावतः इदक्के इरुक्कुற धावति धावतः அப்படியே verb practice இதெல்லாம் அப்படியே verb practice தான் ஓகே தாவந்தி ஓகேவா இத படிங்க அடுத்து இத படிங்க एका बाला कति बालाः खेलन्ति एका बाला बाला இல்ல பாலா கரெக்ட்டா படிக்கணும் இந்த பாலா வாலான்னு படிக்க கூடாது कति बालाः खेलन्ति एका बाला खेलति कति बालाः खेलन्ति द्वे बाले खेलतः कति बालाः खेलन्ति तिस्रः बालः खेलन्ति कति बालाः खेलन्ति चतस्रः बालाः खेलन्ति कति लताः पश्यन्ति एका लता पश्यति कति लताः पश्यन्ति द्वे लते पश्यतः कति लताः पश्यन्ति तिस्रः लताः पश्यन्ति कति लताः पश्यन्ति चतस्रः लताः पश्यन्ति कति मालाः धावन्ति एका माला धावति कति मालाः धावन्ति द्वे माले धावतः कति मालाः धावन्ति तिस्रः मालाः धावन्ति कति मालाः धावन्ति चतस्रः मालाः धावन्ति that is it कति बालाः खेलन्ति एका बाला खेलति कति बालाः खेलन्ति द्वे बाले खेलतः कति बालाः खेलन्ति तिस्रः बालाः खेलन्ति कति बालाः खेलन्ति चतस्रः बालाः खेलन्ति कति लताः पश्यन्ति एका लता पश्यति कति लताः पश्यन्ति द्वे लते पश्यतः कति लताः पश्यन्ति तिस्रः लताः पश्यन्ति कति लताः पश्यन्ति चतस्रः लताः पश्यन्ति कति मालाः धावन्ति एका माला धावति कति मालाः धावन्ति द्वे माले धावतः कति मालाः धावन्ति तिस्रः मालाः धावन्ति कति मालाः धावन्ति चतस्रः मालाः धावन्ति अडियन् धन्यस्मि अडियन् धन्यवादः அடுத்தது அடியன் மாதவ் வாசிக்கலாமா அடியன் செம்மகனோட மியூட்ல சொல்லுங்க அடியன் कति बालाः खेलति एका बाला खेलति कति बाला खेलति द्वे बाले खेलतः कति बालाः खेलति तिस्रः बालाः खेलति कति बालाः खेलति चतुस्रः बालाः खेलति ललनाः खलि कति लताः पश्यन्ति एका लता पश्यति कति लताः पश्यन्ति द्वे लते पश्यतः कति लता लता पश्यन्ति तिस्रः लताः पश्यन्ति
पश्यति कतिललतः पश्यन्ति चतस्रः ललतः पश्यति कतिमालाः धावन्ति एका माला धावति कतिमालाः धावन्ति द्वे माले धावतः कतिमालाः धावन्ति न चे कतिमालाः धावन्ति त्रिस्तः मालाः धावन्ति कतिमालाः धावन्ति चतस्रः मालाः முடிஞ்சதா कति बालाः खेलन्ति एका बाला खेलति कति बालाः खेलन्ति द्वे बाले खेलतः कति बालाः खेलन्ति तिस्रः बालाः खेलन्ति कति लताः पश्यन्ति एका लता पश्यति कति लताः पश्यन्ति द्वे लते पश्यतः कति लताः पश्यन्ति तिस्रः लताः पश्यन्ति कति माला धावन्ति एका माला धावति कति मालाः धावन्ति द्वे माले धावतः कति मालाः धावन्ति तिस्रः मालाः धावन्ति धन्यवादः अडेन ஒரு நிமிஷம் अडेन कति बालाः स्वामी इरु स्वामी अडेन कति बालाः खेलन्ति एका बाला खेलति कति बालाः खेलन्ति एका द्वे बाले खेलता कति बालाः खेलन्ति चतस्रः बालाः खेलन्ति कति लताः पश्यन्ति एका लता पश्यति कति लताः पश्यन्ति द्वे लते पश्यतः कति लताः पश्यन्ति तिस्रः लताः पश्यन्ति कति लताः पश्यन्ति चतस्रः लताः पश्यन्ति कति मालाः धावन्ति एका माला धावति द्वे कति मालाः धावन्ति द्वे माले धावतः कति मालाः धावन्ति
माला धावन्ति चतस्रः मालाः कति मालाः चतस्रः मालाः धावन्ति दण्डोऽस्मि இதோட எடுத்துக்கலாம் again सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वकामानवाप्नोतु सर्वत्र नन्दतु। ओम शान्ति शान्ति शान्तिः। धन्यवादः। शुभरात्रिः। पुनर्मिलामः।